आरम्भं कुर्मः। रामो राजमणिः सदा विजयते, रामं रमेशं भजे। रामेणाभिहता निशाचरचमूः, रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे, भो राम मामुद्धर। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये, ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं, देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। नमः सर्वेभ्यः। वेलकम टू वन एंड ऑल फॉर टुडेस चैंटिंग सेशन. Let's start with the shloka number 22. अद्वैत महोदय. Yes, Mahodaya. एतन् माहात्म्य, मा इज दीर्घ, हा इज दीर्घ, एतन् माहात्म्य संयुक्तम्, एतन् माहात्म्य संयुक्तं, संयुक्तं, डोंट से संयुक्तं, संयुक्तं। गीता सेकंड पद, गीताभ्यासं करोति यः. टू रिमूव द मकार फ्रॉम गीताभ्यासं, नेक्स्ट लेटर इज का, सो फिफ्थ लेटर ऑफ का वर्ग इज का गगन. गीताभ्यासं करोति यः, भ्या इज महाप्राण. कमिंग टू द सेकंड लाइन, थर्ड पाद, सत सतत, टू मेक इट एज सतत फलमवाप्नोति, सतत, सतत, टू टाइम्स, सतत फलमवाप्नोति. ख इज महाप्राण. दुर्लभां गतिमाप्नुयात्, दुर्लभां, टू रिमूव द मकार, नेक्स्ट लेटर इज गा, सो अगेन क वर्ग क क ग गंगा, दुर्लभांग गतिमाप्नुयात्. लेट अस स्टार्ट महोदय. एतन्माहात्म्य संयुक्तम्, एतन्माहात्म्यसंयुक्तम्, एतन्माहात्म्यसंयुक्तम्, नोट महात्मा, महात्म्य, एतन्माहात्म्यसंयुक्तम्, गीताभ्या, से एतन्माहात्म्यसंयुक्तम्, गीताभ्यासं करोति यः, गीताभ्यासं करोति यः, गीताभ्यासं करोति यः, सतत फलमवाप्नोति, ततत् फलमवाप्नोति, ततत् फलमवाप्नोति, दुर्लभां गतिमाप्नुयात्. दुर्लभां गतिमाप्नुयात्, दुर्लभां गतिमाप्नुयात्. उत्तमं महोदय. मेखला प्रकाश भगिनी. यस महोदय. एतन्माहात्म्य संयुक्तम्, एतन्माहात्म्य संयुक्तम्, एतन्माहात्म्य संयुक्तम्, गीताभ्यासं करोति यः, गीताभ्यासं करोति यः, गीताभ्यासं करोति यः, सतत फलमवाप्नोति, ततत् फलमवाप्नोति, सतत् फलमवाप्नोति, दुर्लभां गतिमाप्नुयात्. दुर्लभां गतिमाप्नुयात्, दुर्लभां गतिमाप्नुयात्. उत्तमं भगिनि. नीरजा भगिनी. महोदय. एतन्माहात्म्य संयुक्तं, गीताभ्यासं करोति यः, एतान्माहात्म्य एतान् is not there begin, एतन्माहात्म्य, एतन्माहात्म्य संयुक्तं, गीताभ्यासं करोति यः, गीताभ्यासं, अनुनासिका रूल, गीताभ्यासं करोति यः,
एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् ततत् फलं मवाप्नोति दुर्लभां गतिमाप्नुयात् सतत् फलं मवाप्नोति दुर्लभां गतिमाप्नुयात् उत्तमं भगिनि रमादेवी भगिनी यस् महोदय एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः माहात्म्यसंयुक्तं गीताभ्यासं करोति यः सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् उत्तमं भगिनि धन्यवादः कामाक्षी कल्याण सुंदरम भगिनी नमस्ते महोदय एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् उत्तमं भगिनी भगिनि हा नल केटिदा भगिनी yeah now Okay, the one धन्यवाद who studies the Bhagavad Gita together with this Gita Mahatmya, you will get the fruits mentioned, whatever we have mentioned, phala, whatever mentioned phala in the previous slokas, you will get it, and then otherwise it's very difficult to be attained. That's what he says. In normal way, we will not get the phala. Simply if we sit and if we ask the God to give the phala, no. So if you recite Bhagavad Gita along with Mahatmya, you will get the fruits. That is all our prarabdha and whatever the karma, good and the bad deeds, everything will go and we get the moksha. That's the only the gist of this Mahatmya. धन्यवाद डॉक्टर श्रीधर महोदय हाँ महोदय Yeah, full shloka Mahoday. ये तन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः सतत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् Uttama Mahodaya. Let's move on to the next one, shloka number 23. प्रेमा कोटेश्वरन भगिनी Yes, Mahodaya. Again here also it is Mahatmya. Ma is also dirgha, ha is also dirgha. Mahatmya metad. You should pronounce like this. Mahatmya metad Gitayaha. If there are no dots, you please add to Visarga. That is 2 dots. Mahatmya metad Gitayah. Maya. Gitayaha is 1 word. Then Maya proktam Sanatanam. Mahatmya metad Bhagini, Gita. sloga has to be changed. 22nd this time. No, it is 23rd. Mahatmya metad Gitayaha. First pada. Coming to second pada. Maya proktam. If there is prokta or whatever it is, you add 1 0 there in front of proktam. Maya proktam Sanatanam. Coming to second line, third pada. Gitante cha pathe. Gitante, you don't say. Gitante cha pathe dhyastu. Gitante cha pathe dhyastu. The is Mahaprana. Yaduktam tat phalam labhet. To remove the makara from yaduktam and tat phalam, you know that yaduktam. The next letter is ta. So tata dadana. And tat phalam, I told you ya, la, va comes. You have to use the same la word la. Yaduktan tat phalal labhet. Tat phalal labhet. Yaduktan tat phalal labhet.
Ha is Mahaprana. Bhe is also Mahaprana. Let us start Nandini. Suta uvacha. सूत उवाच सूत उवाच माहात्म्यमेतद्गीतायाः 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 Don't pronounce medad, metad. मेतद्गीतायाः मया प्रोक्तं सनातनम् मया प्रोक्तं सनातनम् मया प्रोक्तं सनातनम् गीतान्ते च पठेद्यस्तु गीतान्ते च पठेद्यस्तु गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलल्लभेत् यदुक्तं तत्फलल्लभेत् यदुक्तं तत्फलल्लभेत् तत्फलल्लभेत् था is महाप्राण तत्फलल्लभेत् तत्फलल्लभेत् तत्फलल tat is not महाप्राण तत्फलल्लभेत् तत्फलल्लभेत् उत्तमं भगिनि सावित्री रमेश भगिनी Yes, sir. सूत उवाच Sudavacha, Sudavacha, माहात्म्यमेतद्गीतायाः Mahatmyak, Mahatmyak, Nedat Gitayaha, Mahatmyamedat Gitayaha, मया प्रोक्तं सनातनम् Maya Proktam Sanatanam, Maya Proktam Sanatanam. गीतान्ते च पठेद्यस्तु गीतान्ते च पठेद्यस्तु पठे पठे गीतान्ते च पठेद्यस्तु उत्तमं यदुक्तं तत्फलल्लभेत् यदुक्तं तत् फलं लभेत् यदुक्तं तत् फलं लभेत् उत्तमं भगिनि थैंक यू मैम सुंदरी भगिनी नमस्ते महोदय नमस्ते सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनम् सूत उवाच माहात्म्यं मे तत्गीतायाः मया प्रोक्तं सनातनं सूत उवाच माहात्म्यं मे तत्गीतायाः मया प्रोक्तं सनातनम् गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलल्लभेत् गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलल्लभेत् गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलल्लभेत् उत्तमं भगिनि विद्यालक्ष्मी भगिनी हाँ महोदय सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनम् सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनम् सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनम् गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलल्लभेत् गीतान्ते च पठेद्यस्तु यदुक्तं तत् फलल्लभेत् गीतान्ते च पठेद्यस्तु यदुक्तं तत् फलल्लभेत् उत्तमं भगिनि कृष्णा पवनी भगिनी नमस्ते भगिनी सूत सूत उवाच one second भगिनि one second. सूत उवाच
माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्। सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्। Uttamam Bhagini, Uttamam. Again the same meaning, that is this greatness or Gita Mahatmya which is eternal as narrated by me, that means Lord is telling, should be read at the end of the study of the Bhagavad Gita, and the fruits mentioned therein will be obtained. So whatever the phala that we have already told from Shloka 1 will be here with this, and then next we will move on to the next one. Shloka. Kritika Vijay Bhagini. Full Shloka. Namaste Bhagini. Full Shloka. उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्. Uttamam Bhagini, Uttamam. We will move on to the next one, Shloka number 24. Gita Udayan Bhagini. Gita Udayan Bhagini. Gayatri Bhagini. Shraunaka Uvacha. Don't confuse Shaunaka. Shraunaka. Shraunaka Uvacha. Coming to the next one. Gitayaschaiva Mahatmyam. Gitayaschaiva Mahatmyam. Yatha Vastutamepad. Yatha is Mahaprana. Coming to second line. Purana Rajana Kshetre. I have been hearing so many people. Purana Rajana Kshetre. Don't say Rajana Kshetre. Put a comma. Purana Rajana Kshetre. Purana Rajana Kshetre. So in between Rajana and Kshetre, one's half Dvitvam Ka. Half Ka will be there. Immediately you should take the after Na, the Ka should come. Rajana Kshetre. Don't say that Raja Nakshetre, meaning will go wrong. Purana Rajana Kshetre. Rajana Kshetre means Raja's regime, that whatever the region he has. Yatena Muni Noditam. Yatena Muni Noditam. Let us start again. Shraunaka Uvacha. Shraunaka Uvacha. Shraunaka Uvacha. Gitayaschaiva Mahatmyam. Gitayaschaiva Mahatmyam. Gitayaschaiva Mahatmyam. Yatha Vastutame Pada. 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 Purana Rajana Kshetre. Purana Rajana Kshetre. Purana Rajana Kshetre. Yatena Muninoditam. Yatena Muninoditam. Yatena Muninoditam. Uttamam Bhagini. Dhanyavad. Gandhimati Bhagini. Yes, Mahodaya. Shraunaka Uvacha. Shraunaka Uvacha. Shauranaka Uvacha. Shraunaka. Shauranaka Uvacha. No, Bhagini. Shauranaka is not there. Shraunaka Uvacha. Shraunaka. Shraunaka Uvacha. Practice. Uvacha. Gitayaschaiva Mahatmyam. Gitayaschaiva Mahatmyam. Gitayaschaiva Mahatmyam. Mahatmyam.
यथा वस्तुतमे पद यथा वस्तुतमे मे पद यथा वस्तुतमे पद पुराणाराजनक्षेत्रे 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 यातेन मुनिनोदितम् यातेन मुनिनोदितम् यातेन मुनिनोदितम् उत्तमं भगिनि थैंक यू हेमावती पी भगिनी आं महोदय श्रौणक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुतमे पद श्रौणक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुतमे पद श्रौणक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुतमे पद उत्तमं पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् उत्तमं भगिनि थैंक यू एन लक्ष्मी भगिनी यस महोदय श्रौणक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुतमे पद श्रौणक उवाच गीतायाश्चैव माहात्म्यं यथा माहात्म्यं नो धा इस् नाट् देयर माहात्म्यं गीतायाश्चैव माहात्म्यं यथा वस्तुतमे पद श्रौणक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुतमे पद पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् उत्तमं भगिनि धन्यवाद राजेश्वरी प्रसन्ना भगिनी नमस्ते भगिनी श्रौणक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुतमे पद पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् भगिनी श्रौणक उवाच शौनक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुतमे पद पुराणाराजनक्षेत्रे यातेन मुनिनोदितम् practice according to the Vishnu Purana, Shravanaka was the son of Grishtamada, a Vedic rishi, and invented the system of the 4 levels of human life. Suta Muhamuni explains Gita Mahatmya shlokas and the meanings to the group of rishis headed by Shravanaka, not Shaunaka, Mahamuni. Shravanaka Muni asked Suta Muni to tell exactly what Gita Mahatmya did wonders in the Kurukshetra at the time of Great War as per his knowledge. That is Suta Muni's knowledge. So now let's see what he has explained. Now full one. Sukanya Nagaraj Bhagini. Full shloka Bhagini. Full shloka. श्रौणक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुतमे पदा पुराणराजनक्षेत्रे यातेन मुनिनोदितम्. Uttama Bhagini. Let's move on to the next one. Shloka number 25.
निर्मला नटराजन भगिनी नमस्ते महोदय। भद्रं सूत उवाच is there. भद्रं भगवता पृष्टं. भद्रं भा is महाप्राण, भगवता भा is महाप्राण, पृष्टं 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 यदि गुह्यतमं परं, यदि गुह्यतमं परं. Coming to the second line, third pada. शक्यते केन तद् वक्तुं, तद् वक्तुं, तद् वक्तुं, तद 2 times, तद् वक्तुं. गीता माहात्म्यमुत्तमं, गीता माहात्म्यमुत्तमं. Let us start again. सूत उवाच, सूत उवाच, सूत उवाच, भद्रं भगवता पृष्टं, भद्रं भगवता पृष्टं, भद्रं भगवता पृष्टं, यदि गुह्यतमं परं, यदि गुह्यतमं परं, यदि गुह्यतमं परं, शक्यते केन तद्वक्तुं, शक्यते केन तत् वक्तुं, शक्यते केन तत् वक्तुं, गीता माहात्म्यमुत्तमम्, गीता माहात्म्यमुत्तमम्, गीता माहात्म्यमुत्तमम्. उत्तमं भगिनि. धन्यवाद। शोभा एरी स्वामी भगिनी यस् महोदय। सूत उवाच, सूत उवाच, सूत उवाच, भद्रं भगवता पृष्टं, भद्रं भगवता पृष्टं, भद्रं भगवता पृष्टं, यदि गुह्यतमं परं, यदि गुह्यतमं परं, यदि गुह्यतमं परं, यदि गुह्य one word, tamam param, all is one. यदि गुह्यतमं परं, यदि गुह्यतमं परं. उत्तमं भगिनि. If you want, you can put a comma. यदि गुह्यतमं परं. Okay, say भगिनि. उषा चंदर भगिनी Wait, she has not. Second line. शक्यते केन तद्वक्तुं, शक्यते, शक्यते केन तद्व्यक्तं, तद्वक्तुं, वक्तुं. You are going to तद्वक्तुं, tell. Yeah. शक्यते केन तद्वक्तुं, शक्यते केन तद्व्यक्तुं, तद्वक्तुं, वक्तुं. तद्वक्तुं, गीतामा. You want to say once more? शक्यते केन तद्व्यक्तुं. Vya is not there. Tadvaktum. तद्वक्तुं. गीता माहात्म्यमुत्तमम्, गीता माहात्म्यमुत्तमम्, माहात्म्य मा and ya. गीता माहात्म्यमुत्तमम्. उत्तमं भगिनि. थैंक यू। उषा चंदर भगिनी आं महोदय। सूत उवाच, भद्रं भगवता पृष्टं, यदि गुह्यतमं परं, सूत उवाच, भद्रं भगवता पृष्ठं, यदि गुह्यतमं परं. सूत उवाच, भद्रं भगवता पृष्ठं, यदि गुह्यतमं परं. उत्तमं भगिनि. शक्यते केन तद्वक्तुं, गीता माहात्म्यमुत्तमम्, शक्यते केन तद्वक्तुं, गीता माहात्म्यमुत्तमम्, शक्यते केन तद्वक्तुं, गीता माहात्म्यमुत्तमम्. उत्तमं भगिनि. धन्यवादः। मेनका शरवणन भगिनी सूत उवाच, भद्रं भगवता पृष्टं, यदि गुह्यतमं परं, सूत उवाच, भद्रं भगवता पृष्टं, यदि गुह्यतमं परं. सूत उवाच, भद्रं भगवता पृष्टं, यदि गुह्यतमं परं. शक्यते केन तद्वक्तुं,
गीता माहात्म्यमुत्तमम् शक्यते केन तद्वक्तुं गीतामाहात्म्यमुत्तमम् शक्यते केन तद्वक्तुं गीतामाहात्म्यमुत्तमम् उत्तमं भगिनी विमला भगिनी यस् महोदय सूत उवाच भद्रं भगवता पृष्टं यदि गुह्यतमं परं शक्यते केन तद्वक्तुं गीतामाहात्म्यमुत्तमम् सूत उवाच भद्रं भगवता पृष्ठं यदि गुह्यतमं परं शक्यते केन तद्वक्तुं गीतामाहात्म्यमुत्तमम् उत्तमं भगिनी Now धन्यवादः Suta Muni says that who is capable of telling the hidden Mahatmya of Gita, which is most sacred text. You are asking me, it's a great value for me. So that means he thinks that I'm great. It has a great value for me to explain you about the Gita Mahatmya. That's all. Ganesh Prasad Mahodaya. Full shloka Mahodaya. Yes, madam. Suta uvacha bhadram bhagavata prushtham yadi guhyatamam param shakyate kena tadvaktum gita mahatmyamuttamam. Uttamam Mahodaya. Uttamam Mahodaya. Thank Let's you, move on to the next one. Shloka number 26. Ramya Bhagini. Yes, madam. Next one. No? Samsara Sagaram Ghoram. Samsara Sagaram. Makara we have to remove. Gha is there next word. Gha ka ka ga ganga. So it fifth letter of ka varga. So Samsara Sagarang Ghoram. Gho is Mahaprana. Samsara Sagarang Ghoram. Kartu Michyati Yonaraha. Kartu Michyati Yonaraha. Again I repeat, Kartu Michyati Yonaraha. Next, second line, third pada, Yasyantaha Karanam Nityam. Now to remove the visarga after Yasyanta, next letter is Ka. So Yasyantah Karanam. Yasyantah Karanam. To remove the Makara from Karanam, next letter is Na. So Yasyantah Karanan Nityam. Yasyantah Karanan Nityam. Gitayam Ramate Sada. If you want, you can put a comma after Gitayam Ramate Sada. Kartu Michyati Yonaraha. Kartu comma Michyati comma Yonaraha. Let us start beginning. Samsara Sagarang Ghoram. Samsara Sagarang Ghoram. Samsara Sagarang Ghoram. Kartu Michyati Yonaraha. Kartumichyati yonaraha. Kartumichyati yonaraha. Yasyantah Karanan Nityam. Yasyantah Karanan Nityam. Yasyantah Karanan Nityam. Gitayam Ramate Sada. Gitayam Ramate Sada. Gitayam Ramate Sada. Uttamam Bhagini. Rajan Narayanan Mahodaya. Mahoday. Samsara Sagarang Ghoram. Samsara Sagarang Ghoram. Samsara Sagarang Ghoram. Kartumichyati Yonaraha. Kartumityasi Yonaraha. Michyati. Kartumityasi Yonaraha. Michyasi is not there. Michyati. Kartumityasi Yonaraha. Correct that. Michyasi is they are saying. Michyati. Yasyantah Karanan Nityam. Yasyantah Karanan Nityam. Yasyantah Karanan Nityam. Gitayam Ramate Sada. Gitayam Ramate Sada.
गीतायां रमते सदा। उत्तमं महोदय। उषा भगिनी। संसारसागरं घोरं कर्तुमिच्छति यो नरः। संसारसागरं घोरं कर्तुमिच्छति यो नरः। संसारसागरं घोरं कर्तुमिच्छति यो नरः। यस्यान्तःकरणं नित्यं गीतायां रमते सदा। यस्यान्तःकरणं नित्यं गीतायां रमते सदा। यस्यान्तःकरणं नित्यं गीतायां रमते सदा। उत्तमं भगिनि। वसन्तराजा भगिनी। Yes, sir. संसारसागरं घोरं कर्तुमिच्छति यो नरः। संसारसागरं घोरं कर्तुमिच्छति यो नरः। संसारसागरं घोरं कर्तुमिच्छति यो नरः। यस्यान्तःकरणं नित्यं गीतायां रमते सदा। यस्यान्तःकरणं नित्यं गीतायां रमते सदा। यस्यान्तःकरणं नित्यं गीतायां रमते सदा। उत्तमं भगिनि, उत्तमं। रजनी सुब्रह्मण्यं भगिनी। यस महोदय। संसारसागरं घोरं कर्तुमिच्छति यो नरः। यस्यान्तःकरणं नित्यं गीतायां रमते सदा। संसारसागरं घोरं कर्तुमिच्छति यो नरः। यस्यान्तःकरणं नित्यं गीतायां रमते सदा। Uttamam Bhagini. Any human being desiring to manage the difficult suffering situation in their life, that is in their samsaram, can do very easily by taking refuge in Bhagavad Gita. And if the person keeps practicing daily, if he practice every day, all the suffering situations, whatever we are suffering, it can easily vanish. Advaita Mahodaya. Yes, Mahodaya. Full shloka, Mahodaya. संसारसागरं घोरं कर्तुमिच्छति यो नरः। यस्यान्तःकरणं नित्यं गीतायां रमते सदा। Uttamam Mahodaya. Let's do the revision. Ramya Bhagini. Yes, Bhagini. Shloka number 22. Etan mahatmya Etan is not there. Etan maha, ma and ha are dirgha. Etan. I'm sorry. Etan mahatmya sanyuktam gītābhyāsam karoti yaha satat phalamavapnoti durlabhaṃ gatimāpnuyāt. Uttamam Bhagini. Uttamam. Shloka number 23. Vasanta Palaniswami Bhagini. Namaste Mahodaya. Will you be able to chant this? Suta uvacha. Suta uvacha. Suta uvacha. Only once is okay. It's a revision. Mahatmyametad Gītāyāh. Mahatmyametad Gītāyāh. Maya proktam sanatanam Gītānte sapadetyastu yaduktam tat palalapet. Uttamam Bhagini. Practice.
ಪ್ರಾಕ್ಟೀಸ್ ಪಣ್ಣಿ ಕಾಮಾಕ್ಷಿ ಕಲ್ಯಾಣ ಸುಂದರಂ ಭಗಿನಿ ಸೇಮ್ ಶ್ಲೋಕ ಭಗಿನಿ आं भगिनि सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्। उत्तमं भगिनि उत्तमं धन्यवादः भगिनि। मेखला प्रकाश भगिनी Bhagini, we don't have the numbers in this Tamil 24 verse. 24 No, Shravnaka. Mahapranas, no. Yeah, even we too That- don't have that one, so we just one after another we have put. This is 24. You mark it, then you will automatically everything will come. Okay, I'll try. Geetaya. No, Shraunaka uvacha. Sorry. Shraunaka uvacha Geetayashchaiva mahatmyam yatavastutame pada पुराणाराजनक्षेत्रे यत् यातेन मुनिनोतिथम्। उत्तमं भगिनी उत्तमं। श्लोका नंबर 25 प्रेमा कोटीश्वरन भगिनी यस महोदय। भद्रं भगवता सूत उवाच सूत उवाच भद्रं भगवता भृष्टं पृष्ठं न भगिनी पृष्ठं भद्रं भगवता पृष्ठं यदि गुह्यतमं परं शक्यते केन तत् वक्तुं गीतामाहात्म्यमुत्तमम्। उत्तमं भगिनी। नीरजा भगिनी संसारसागरं घोरं कर्तुमिच्छति यो नरः यस्यान्तःकरणं नित्यं गीतायां रमते सदा। उत्तमं भगिनी। Yeah, let me recite the shlokas. एतन्माहात्म्य संयुक्तं गीताभ्यासं करोति यः स तत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात्। सूत उवाच माहात्म्यमेतद्गीतायाः मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्। श्रौणक उवाच गीतायाश्चैव माहात्म्यं यथा वस्तुतमे पद पुराणाराजनक्षेत्रे यातेन मुनिनोदितं। सूत उवाच भद्रं भगवता पृष्ठं यदि गुह्यतमं परं शक्यते केन तद्वक्तुं गीतामाहात्म्यमुत्तमम्। संसारसागरं घोरं कर्तुमिच्छति यो नरः यस्यान्तःकरणं नित्यं गीतायां रमते सदा। समापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। धन्यवादः सर्वेभ्यः। पुनर्मिलामः। राम राम राम। धन्यवादः भगिनी। राम राम। धन्यवादः महोदय। थैंक यू मैडम। धन्यवादः महोदय।